जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। अष्टमोऽध्यायः अक्षरपरब्रह्मयोगः, 14तमः श्लोकः। अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः। ओम। गीताचार्यः श्रीकृष्ण परमात्मा सार्जुनम् अस्मान् सर्वान् अक्षरपरब्रह्मयोगं शिक्षयति। परमात्मा वदति, अर्जुन, एतावत् पर्यन्तम् ऐश्वर्यं प्राप्तुं तथा आत्मदर्शनं प्राप्तुं काङ्क्षिणः कृते उपासनक्रमान् उत ध्यानक्रमान् अहम् उपदिष्टवान्। तथा आत्मदर्शनं प्राप्तुं ये इच्छन्ति तेभ्यः जननमरणचक्रात् विमुक्ताः भवितुमपि इच्छा भवितव्या इत्यपि अहम् उक्तवान्। इदानीं कृष्ण, अहं त्वामेव प्राप्तुम् इच्छामि इति यः भक्तः वदति तस्य विषये वदामि। यथा पूर्वोक्तं मया, एषः एव श्रेष्ठः भक्तः तथा ज्ञानी इत्यपि ज्ञायते। एषः श्रेष्ठः भक्तः मां प्राप्तुं किं करोति इति जानासि वा? अनन्यचेताः भूत्वा नित्यशः सततं च लौकिकभोगान् न चिन्तयन् सः मामेव स्मरति। मां विना तस्य मनसि अन्यत् किमपि चिन्तनं न भवति, तथा मम अपेक्षया कस्मिंश्चित् अपि अधिकं स्नेहं न भवति। मयि अत्यधिकस्नेहभावं भवति इति कारणात् तस्य मनसि मम चिन्तनमेव प्रवहति। यदा मम अपेक्षया सः भक्तः अन्यत् किमपि चिन्तयितुं न शक्नोति तदा अहमपि तस्य चिन्तायाम् एव भवामि। सः भक्तः मां प्राप्तुम् आवश्यकान् सर्वान् व्यवस्थान् अहमेव करोमि अर्जुन। तस्मात् श्रेष्ठभक्तात् व्यावृत्तः भवितुम् अहमपि न इच्छामि। मां प्राप्तुं यत्किमपि पापानि यानि बाधकानि भवन्ति चेत् तानि पापानि अहं विनश्यामि। तस्य श्रेष्ठभक्तस्य ध्याने एव मां प्रत्यक्षं द्रष्टुम् अहं तस्मै अनुग्रहं करोमि। अर्जुन, सः स्वसस्नेहभक्त्या यदा मां ध्यायति तदा सः निश्चयेन मम दिव्यनिवासं प्राप्तुम् अहं व्यवस्थां करोमि। यदा सः मम निवासं प्राप्स्यति तदा अहं मम अङ्गे उपविश्य आश्रयन्तं तं भक्तम् अनुग्रहं करोमि। अर्जुन, मम प्रियभक्तस्य कृते मम उत्तरदायित्वं भवति। मम श्रेष्ठभक्तस्य कृते मम दायित्वं स्नेहं च दृढं भवति अर्जुन। एवं स्वश्रेष्ठभक्तस्य कृते यः भक्तः श्रीकृष्णमेव प्राप्तुम् इच्छति, श्रीकृष्णपरमात्मा स्वदायित्वं स्नेहं च अत्र स्पष्टतया विवृणोति। श्रीकृष्णपरमात्मानम् उत श्रीमन्नारायणमेव प्राप्तुं यः भक्तः इच्छति तं भक्तं प्रति श्रीकृष्णपरमात्मनः दायित्वं स्मरन्तः
श्रीकृष्णपरमात्मानं प्राप्तुं सततं नित्यशः च श्रीकृष्णपरमात्मनः ध्यानं स्नेहं च कुर्वन्तः तस्य चिन्तनेन विना जीवितुं न शक्नुमः इति अवस्थां प्राप्तुं प्रयत्नं कुर्वन्तः वयं सर्वे श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। अनन्यचेताः सततं यो मां स्मरति नित्यसः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः। श्रीमद्भगवद्गीतायाः सारांशः अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्य पूजा, तपः, यज्ञः किमपि नास्ति एव। एताः 8 प्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् 8 प्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। अनन्यचेताः सततं यो मां स्मरति नित्यसः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः। ॐ
अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः।